अभिवादे अहमस्मिरिच अत्र भवतां भवतीनां च स्वागतं डीडी न्यूज वार्ता प्रसारणे अस्मिन् अथ वार्ताः। प्रधानमंत्री नरेन्द्र मोदी अद्य जलशोष प्रभावित उत्तर प्रदेश महाराष्ट्र कर्नाटक प्रदेशानां मुख्यमंत्रिभिः सह पृथक् पृथक् मेलिष्यति। राज्यत्रयमिदं इदानीं जलाभाव जलशोष संकटे पीडितम्। प्रधानमंत्री अस्याः स्थितेः राज्यानां कार्यजातस्य च समीक्षा करिष्यति। रक्षामन्त्रिणा मनोहर परिकरेण लोकसभायां ध्यानाकर्षण चर्चायां भणितं यत् अतिविशिष्ट जनेभ्यः उदग्रयान क्रयणे इटली देशस्य अगुस्ता वेस्टलैंड इति समवायस्य लाभार्थं मानकेषु परिवर्तनं जातं, येन स्वतः इदं प्रतीयते यत् प्रवञ्चनायां अस्यां कः संलिप्तोऽस्ति। तेन प्रोक्तं यत् प्रशासनं प्रवञ्चनायां संलिप्तं कमपि जनं न विमोक्षयति। उत्तराखंड विधानसभायां शक्ति परीक्षणार्थं उच्चतम न्यायालयस्य परामर्शे केन्द्र प्रशासनं सन्नद्धम्। अस्य मासस्य दशम दिनांके सभायां शक्ति परीक्षणं भविष्यति, यस्मिन् कांग्रेस दलस्य नवविद्रोही विधायकाः सहभागित्वं कर्तुं न शक्ष्यन्ति। संप्रति द्रुतवार्ताः। केन्द्रीयान्वेषण अभिकरणेन अगुस्ता प्रकरणे प्राक्तन वायुसेना प्रमुखस्य केपी त्यागिना भ्रातृत्रयं गौतम खेतानं च अद्यापि स्वीय सम्मुखं प्रस्तुत्यर्थं निर्दिष्टम्। सीबीआई इत्यनुसारेण संजीव त्यागिना मध्यस्थाभ्यां हश्के गैरोसा इत्येताभ्यां वित्तीय विनिमयस्य तथ्यं स्वीकृतम्। भाजपादलस्य सांसदैः अगुस्ता प्रवञ्चना प्रकरणमधिकृत्य संसदभवन परिसरे महात्मगान्धिनः प्रतिमायाः पुरतः विरोधप्रदर्शनं कृतं। तेषां हस्ते भ्रष्टाचार विरोधे पताकाः आसन्। उच्चतम न्यायालयेन तस्यां याचिकायां केन्द्र प्रशासनं केन्द्रीयान्वेषण अभिकरणञ्च प्रत्युत्तरं दातुं निर्दिष्टमस्ति, यस्याम् अगुस्ता उदग्रयान क्रय प्रवञ्चना प्रकरणे इटली देशस्थ न्यायालये नामोल्लिखित नेतॄन् अन्यजनान् विरुध्य प्रथम सूचना प्रतिवेदनं पञ्जीकारयितुं निवेदनम् आसीत्। तमिलनाडु केरल पुदुच्चेरी राज्येषु विधानसभा निर्वाचनार्थं प्रचाराभियानं सजवं प्रवर्तमानम्। त्रिषु अपि राज्येषु अस्य मासस्य षोडश दिनांके मतदानं भविष्यति। प्रधानमन्त्रिणा नरेन्द्र मोदिना केरल राज्ये पालघाट स्थले तमिलनाडु राज्ये होसुर चेन्नई नगरयोः नैर्वाचनिकी जनसभां सम्बोधितवान्। बिहार प्रदेशे पशु आहार प्रवञ्चना प्रकरणस्य एकस्मिन् वाद प्रकरणे राष्ट्रीय जनता दल प्रमुख लालू प्रसाद, प्राक्तन मुख्यमंत्री जगन्नाथ मिश्रा, प्राक्तन सांसद आरके राणा समुपेत्य एकोनत्रिंशदभियुक्ता केन्द्रीयान्वेषणाभिकरणस्य विशेष न्यायालये समुपस्थिता सञ्जाता। सेनया जम्मू कश्मीर प्रदेशस्य कुपवाड़ा जनपदे उपनियंत्रण रेखामुल्लंघ्य आतंकिनां प्रवेशयत्नं निराकृतं। प्रतिसंघर्षे एका भट व्रणितो जातः। उच्चतम न्यायालयेन सहारा प्रमुखाय रायसुब्रताय प्रतिभूति प्रदत्तः। मातुः निधनमालक्ष्य सप्ताह चतुष्टय पर्यन्तं प्रतिभूतिरयं वर्तते। आईसीएसई इत्यनेन दशम द्वादश कक्षयोः परीक्षा परिणामः घोषितः। द्वादश कक्षायां अद्य मांडी, दशम कक्षायां अभिनीत परिचयस्य शीर्षस्थानं प्राप्तवन्तौ। कनाडा देशस्य अल्बर्टा प्रान्ते दावाग्निना मालक्ष्य आपत्स्थितिर्घोषिता। दावाग्निना फोर्ट मैक मरे नगरस्य 88,000 वासिनः नगरं त्यक्तवन्तः। अद्यावधि 16,000 भवनानि क्षतिग्रस्तानि सञ्जातानि। सानिया हिंगिस युगलेन मैड्रिड मास्टर्स टेनिस स्पर्धायाः अन्तिचक्रे स्थानम् अधिगतम्। उपान्त्यचक्रे आभ्यां वानिया किंग एला कुद्रित्सेवा पराभूते। डीडी न्यूज दर्शकाः सविनयं ज्ञाप्यन्ते यत् वार्तावली इति साप्ताहिक संस्कृत कार्यक्रमस्य प्रसारणम् अद्य सायं 6:30 भविष्यति। एतस्य च पुनः प्रसारणं रविवासरीय मध्याह्ने 12:30 भविता। Distribution of India as the 0 and the 9 numbers and then the place value system. There is a huge amount of mathematics untapped in Sanskrit. From the Kerala School of Mathematics. Devagana Putayam, Rishigana Sadhitayam, Sanskrit Bhasayam, Nihitasya, Ranjanatmak Prabodhanam hi Purakala Deva Bharate Prasaritamasti. Haina Suyakshamadhritihi. व
वार्ता संस्करणमेतत् सम्पद्यते अधुना अभिनव वार्ताभिः सह पुनः उपस्थास्यामः भूयात् तावत् मङ्गलम्।